व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयादनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकस्य डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य तृतीयपादस्य विचारः प्रचलति। अद्य इको ह्रस्वोऽङो गालवस्य एकतद्धिते च खित्यनव्ययस्य इत्येतेषां सूत्राणां विषये विचारः जायमानो वर्तते। तत्र इको ह्रस्वोऽङो गालवस्य इति सूत्रविषये काशिकाकारः कथयति यत् इङन्तस्य अङयन्तस्य उत्तरपदे परे ह्रस्वः भवति। गालवस्य आचार्यस्य मतेन तेन पाणिनिमते न भवति इति कृत्वा वैकल्पिकी प्रवृत्तिः भवति एतस्य सूत्रस्य। यथा ग्रामण्याः पुत्रः ब्रह्मबन्धोः पुत्रः। अत्र किमस्ति ब्रह्मबन्ध्वाः पुत्रः एवमस्ति। अत्र ऊकारः दीर्घ ऊकारः वर्तते। अत्र एगान्तः अङयन्तः शब्दः भवति। ग्रामणी शब्दः ब्रह्मबन्धु शब्दः। उत्तरपदे परे अत्र भवति अत्र पुत्र शब्दः। तो तस्मिन् पुत्रे इत्युत्तर शब्दे परे उत्तरपदे परे अत्र गालवस्य आचार्यस्य मतेन ग्रामणी शब्दस्य ईकारस्य अत्र ह्रस्वः भवतेन विकल्पेन तेन ग्रामणीपुत्रः ग्रामणीपुत्रः एवं ब्रह्मबन्धुपुत्रः ब्रह्मबन्धुपुत्रः इति रूपद्वयं भवति अत्र अनयोः उदाहरणयोः। अत्र प्रश्नः भवति इगन्तस्य अङयन्तस्य इति कथनस्य कः आशयः, किमर्थम् एतत् कृतं वर्तते। तदा उच्यते यदा इङन्तस्य इति नोच्यते तर्हि खट्वापादः मालापादः इत्यत्रापि स्यात्। अत्र न भवेद् ह्रस्वः एतदर्थम् अत्र इगन्तस्य इत्युक्तं वर्तते इको ह्रस्वः इत्यर्थः। अङ्ग्यः इति किं? गार्गीपुत्रः वात्सीपुत्रः गार्गीपुत्रः वात्सीपुत्रः। अत्र किमस्ति? अत्र गार्ग्य शब्दात् अत्र यञश्च इति सूत्रेण ङि प्रत्ययः वर्तते। अतः ङन्तत्वम् अत्र अस्ति। अतः अत्र ह्रस्वः न भवति गार्गीपुत्रः वात्सीपुत्रः इत्यत्र। गालवग्रहणं पूजार्थम् इत्यपि कस्यचित् मतं वर्तते। अथ च एतस्मिन् सूत्रे तावत् पूर्वसूत्रात् एक हलादो पूरितव्येन्यतरस्याम् इत्यस्मात् अत्र अन्यतरस्याम् इति ग्रहणस्य अनुवृत्तिर्भवति। एतदपि केचन तत्र व्याख्यायन्ति। अपरं तत्र कथनं वर्तते अत्र या विभाषा सा व्यवस्थिता वर्तते। अर्थात् कुत्रचित् एतस्य सूत्रस्य प्रवृत्तिर्नैव भवति। यदा कारिषगन्धिपुत्र कारसगन्ध्याः पुत्र कारिषगन्धिपुत्र भवति अत्रापि अङयन्तः एव ईकारः वर्तते। एतस्य ह्रस्वः न भवति। एवमेव इयङ् उवङ् भाविनाम् अव्ययानां च न भवति। यथा श्रीकुलं भ्रूकुलं काण्डीभूतं ऋषलीभूतम् अत्रापि इयङ् भावी एते शब्दाः ये वर्तन्ते। इवङ् भाविनाम् अव्ययानां च अव्ययानामपि न भवति। एवम् अत्र तथा प्रतिपादितं। भ्रूपुंसादीनां तु भवत्येव। भ्रूपुंसः भ्रूकुटिः
अत्र भ्रूपुंसः भ्रूपुंसः भ्रूकुटिः भ्रूकुटिः इति भवति, अपरा भ्रूपुंसेदनाम् अकारः भवति इति वक्तव्यम् इति कश्चित् कथनं वर्तते। तेन भ्राकुंसः भ्रकुटिः इत्यपि भवति। तो इत्थम् एतत्सूत्रस्य विषये काशिका ग्रन्थे व्याख्यानं वर्तते। अधुना वयं भाष्यदृष्ट्या विचारयामः। भाष्यकारः एतस्मिन् विषये कथं प्रतिपादयति। भाष्यकारः कथयति इको ह्रस्वत्वम् उत्तरपदमात्रे। इकः यद् ह्रस्वं भवति अनेन सूत्रेण तत्र किमपि उत्तरपदं भवतु नाम एतस्मिन् उत्तरपदे एव ह्रस्वः भवति इति तु न, अपितु यत्किञ्चिदपि उत्तरपदेषु सत्सु अत्र पूर्वपदस्य अङ्यन्तस्य इकः अत्र ह्रस्वः भवति इति तात्पर्यम्। इहापि यथा स्यात् अलाबु कर्कन्दु दृण्भु फलम् अत्रापि भवति। अलाबु शब्दः, कर्कन्दु शब्दः, दृण्भु शब्दः अत्रापि भवति। अत्र सामान्यम् उत्तरपदं स्वीकृत्य एतत् प्रतिपाद्यते। किं पुनः कारणेन सिद्ध्यति? अर्थात् सामान्यापेक्षया व्यभिचारी उत्तरपदत्वं तस्मिन्नपि स्यात्। तात्पर्यं किम् भवति? अत्र उत्तरपदमात्रे इति यत् कथनं वर्तते तद्विषये अत्र कैयटः प्रतिपादयति यस्य अन्यस्य अपेक्षया व्यभिचारि उत्तरपदं तस्मिन् न भवति तस्मिन्नपि भवति इत्यर्थः। यस्य अन्यापेक्षया, यस्य अन्यापेक्षा इत्यस्य किं तात्पर्यं भवति? अर्थात् यथा कथञ्चित् यस्य उत्तरपदत्वं तस्मिन्नपि परतः तत्रापि भवति। तेन कर्कन्धु शब्दस्य दृण्भु शब्दापेक्षया पूर्वपदत्वेपि तस्मिन् परतः अलाबु शब्दस्य ह्रस्वः भवति। तो एवं यस्मिन् कस्मिन्नपि उत्तरपदे कृत्वा अत्र अलाबु कर्कन्धु दृण्भु, अलाबुश्च कर्कन्धुश्च दृण्भुश्च इति अलाबु कर्कन्धु दृण्भः तेषां फलम् अलाबु कर्कन्धु दृण्भु फलम्। तत्र कर्कन्धु उत्तरपदे अलाबु घटकस्य उकारस्य, दृण्भु उत्तरपदे कर्कन्धु घटकस्य उकारस्य, अथ च फले उत्तरपदे दृण्भु उकारस्य ह्रस्वः भवति। एवं सर्वत्र ह्रस्वः भवति इति तात्पर्यं वर्तते भगवतः भाष्यकारस्य। सर्वान्ते लोकविज्ञानं लोकविज्ञानार्थी यदेतत् सर्वान्त्यं पदं तस्मिन् पूर्वपदस्य ह्रस्वत्वं स्यात् इति कस्यचित् तात्पर्यं वर्तते। अर्थात् यत् उत्तरपदं सर्वान्ते स्यात्, तो लोकविज्ञानादि यदेतत् सर्वान्त्यं पदं तस्मिन् परे यत् पूर्वपदं तस्य ह्रस्वः इति तात्पर्यम् एतस्य वर्तते। अथवा एवं विग्रह करिष्यते अलाबुश्च कर्कन्धुश्च अलाबु कर्कन्धौ अलाबु कर्कन्धौ च दृण्भुश्च इति अलाबु कर्कन्धु दृण्भः अलाबु कर्कन्धु दृण्भूनां फलम् इति अलाबु कर्कन्धु दृण्भु फलम्। तात्पर्यं किं भवति? यदा सर्वान्ते लोकविज्ञानम् इति ज्ञायते तदा तु अलाबु शब्दस्य अत्र ह्रस्वः न स्यात्, यतो कर्कन्धु शब्दः सर्वान्ते नास्ति। एवं कर्कन्धु इत्यत्रापि ह्रस्वः न स्यात्, दृण्भु सर्वान्ते नास्ति। अतः अयं विग्रहः एतस्य क्रियते। पूर्वम् अत्र अलाबु कर्कन्धु इति शब्दद्वयमादा अत्र द्वन्द्वः। अलाबुश्च कर्कन्धुश्च इति अलाबु कर्कन्धो, अत्र अलाबु शब्दः सर्वान्ते कर्कन्धो इति उत्तरपदे परे अत्र ह्रस्वः भवति। अनन्तरम् अलाबु च कर्कन्धौ च अलाबु कर्कन्धो इति जातम्। अलाबु कर्कन्धौ च दृण्भुश्च,
तदा उत्तरपदे अत्र कर्कन्द द्रंभू इति भवति, अन्ते भवति। तस्मिन् परे अत्र कर्कन्दु घटकस्य उकारस्य अत्र ह्रस्वः भवति, तेन अलावु कर्कन्दु द्रन्भ्वः इति रूपं जायते। अनन्तरम् अलावु कर्कन्दु द्रन्भूनां फलम् इत्युच्यते यदा, तदा फल इति उत्तरपदे यः फल इति शब्द उत्तरपदम् अत्र सर्वान्ते वर्तते, तस्मिन् परे अत्र ह्रस्वः भवति। एवं रीत्या अत्र समासत्रयं स्वीक्रियते। पूर्वम् अलावु कर्मकन्धौ इत्यत्र, अनन्तरम् अलावु कर्कन्धु द्रन्भू इत्यत्र, अनन्तरम् अलावु कर्कन्धु द्रन्भूनां अत्र फलपदेन सह समासः। एवं रीत्या अत्र सर्वत्र ह्रस्वः भवितुम् अर्हति इति विचारे। यद्येवं द्रन्भः पूर्वनिपातः प्राप्नोति, द्रन्भः अत्र पूर्वनिपातः स्यात् यदा एवं विग्रहः क्रियते। कथं? राजदन्तादिषु पाठः करिष्यते, द्रम्भिति शब्दस्य राजदन्तादिषु पाठः भवति, तदा एतस्य पूर्वनिपातस्य राजदन्तादिषु परम् इति रीत्या। अथवा भवतु नाम अत्र भिन्नः विग्रहः अस्माभिः क्रियते, तेन राजदन्तादिषु इत्यत्रापि दोषः न स्यात्। कथं विग्रहः करिष्यते? द्रन्भः फलं द्रम्भुफलम्, कर्कन्धुश्च द्रन्भुफलं च इति कर्कन्धु द्रन्भुफलम् इति भवेत्। अनन्तरम् अलावुश्च कर्कन्धु द्रन्भुफलं च इति अलावु कर्कन्धु द्रन्भुफलम् इति एवं विग्रहः करिष्यते, तर्हि दोषः न भवति। अत्र अलावुश्च कर्कन्धु द्रन्भुफलं च अनयोः समाहारः। अत्र यद्यपि समाहार इति शब्दः नास्ति, तथापि नपुंसकलिङ्गम् एकवचनं च वर्तते इति कृत्वा अत्र एवं भूतम् अत्र स्वीकर्तुं शक्यते। तेन अलावुश्च कर्कन्धु द्रन्भुफलं च अनयोः समाहारः अलावु कर्कन्धु द्रन्भुफलम् इति एवं विग्रह स्वीकारे अत्र राजदन्तादिषु परम् इत्यस्यापि या आशंका पूर्वं कृता सापि न भवति, अनेन सिद्ध्यति। तेमपि फलेन आकृतः अभिसम्बन्धः भवति, अत्र फलेन आकृतः अभिसम्बन्धः भवति। अत्र उच्यते अयं दोषः नास्ति। कथं? प्रत्येकं फलशब्दः परिसमाप्यते। अत्र फलेन अकृतः अभिसम्बन्धः भवति, अर्थात् फलेन सम्बन्धः न स्यात् इत्तात्पर्यम्। तदा उच्यते प्रत्येकं फलसम्बन्धः, अर्थात् द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकं विसम्बधेत् इत्यर्थया अत्र कर्कन्द तत्र रूपं स्यात्। अत्र अलावु फलं कर्कन्धु फलं द्रन्भुफलम् एव रूपेण सर्वत्र फलशब्दस्य अन्वयः स्यात्, तेन अत्र न कश्चन दोषः। अग्रे तावत् वार्तिकमस्ति। इयं उवङ् व्ययप्रतिषेधः, इयं उवङ् भाविनाम् अव्ययानां च प्रतिषेधः वक्तव्यः। यथा श्रीकुलम् इत्यत्र श्रीशब्दः तत्र इयं भावी वर्तते। भूकुलम् इत्यत्र भूशब्दः उवङ् भावी वर्तते। एवं काण्डीभूतं काण्डीशब्दः च्युप् प्रत्ययान्तत्वात् अत्र अव्यय भावी वर्तते, अव्यय वर्तते। एवं काण्डीभूतं कुण्डीभूतं वृषलकुलम् इत्यत्र सर्वत्रापि छि प्रत्ययान्तत्वात् अव्ययस्य सत्त्वात् अत्र न भवति, अत्र न ह्रस्वः इत्यर्थः। अभ्रूकुंसादीनाम् इति वक्तव्यम्, अर्थात् भ्रूकुंसादि शब्दानामपि अत्र ह्रस्वः न भवति। भ्रूकुंसः अत्र एवं अत्र नहीं क्षम्यतां, तत्र अत्र अभ्रूकुंसादीनाम् इति वक्तव्यम्, अर्थात् अयं निषेधः भ्रूकुंसादि विषये न भवति। कथं भूता निषेधः? इयं उवङ् अव्ययप्रतिषेधः इति अयं प्रतिषेधः। तत्र भ्रूकुंसादीनां विषये न प्रवर्तते, तेन भ्रूकुंसः भ्रूकुटिः इति भवति, वैकल्पिकः अत्र ह्रस्वः भवति। अपर आह अकारो भ्रकुंसादीनां वक्तव्यम्, अर्थात् अकारादेशः भवति अत्र भ्रूकुंसादिषु, तेन भ्रकुंसः भ्रकुटिः इति भवति। तो एवं एतत् सूत्रस्य सम्यक् व्याख्यानं भगवता भाष्यकारेण विहितम्। अग्रे तावत् सूत्रं वर्तते एकतद्धिते च। एकतद्धिते इति शब्दस्य इति सूत्रस्य किं तात्पर्यम् इति विषये काशिकाकारः भवति। एक शब्दस्य तद्धिते उत्तरपदे ह्रस्वः भवति,
अर्थात तद्धिते उत्तरपदे यह एक शब्दः स्त्रीलिंगः दीर्घः वर्तते तस्य ह्रस्वः भवति। यथा एकस्याः आगतम् ऐकरूप्यम्। अत्र एकस्याः आगतः इति विग्रहे अत्र एक शब्दात् अत्र रूप्यप्यत्रयः भवति। अत्र तेन अत्र एक शब्दः अत्र असहायवाची भवति। असहायादि वचनः अयम् एक शब्दः इति व्याख्याति तावत् पदमञ्जरीकारः। एक रूप्यम् इत्यत्र हेतु मनुष्योभ्यन्यतरस्याम् इति सूत्रेण अत्र रूप्य प्रत्ययः तेन एक रूप्यम् इति भवति। अत्र एकस्याः रूप्यम् इति एका रूप्यम् इति स्यात्, किन्तु अत्र रूप्य इति तद्धिते उत्तरपदे एक शब्दस्य ह्रस्वः भवति, तर्हि एक रूप्यं भवति। एवमेव एकमयम्, एकस्याः विकारः इति एकमयम्, अत्रापि मयट् प्रत्ययः भवति, मयट् च इति सूत्रेण। एवमेव एकस्य भावः एकत्वं तस्वास्तत्र इति त्व प्रत्ययः। एवं एकता इत्यत्र तल् प्रत्ययः। सर्वत्र अत्र एतेषु उत्तरपदेषु तद्धित प्रत्ययेषु सत्सु अत्र अनेन सूत्रेण ह्रस्वः भवति। एकस्या क्षीरम् एक क्षीरम् एक दुग्धम्। तो अत्र एक शब्दः अत्र उत्तरपदे वर्तते। एक शब्दस्तद्धिते उत्तरपदे, तद्धिते परे उत्तरपदे परे भवति। तेन अत्र तद्धिते परे इत्यस्य उदाहरणं तत्र एक रूप्यम् एकमयम् एकत्वम् एकता इति। उत्तरपदे परे इत्यस्य एकस्या क्षीरम् एक क्षीरम् एक दुग्धम् इति। एवं भूतानि एतानि तत्र उदाहरणानि यत्र दत्तानि सन्ति। अत्र उच्यते लिंग विशिष्टस्य ग्रहणम् एक शब्दस्य ह्रस्वत्वं प्रयोजयति। लिंग विशिष्टस्य नाम लिंग बोधक प्रत्यय विशिष्टस्य। लिंग बोधक प्रत्यय विशिष्टस्य अत्र ग्रहणत्वात् एक शब्दस्य ह्रस्वत्वं प्रयोजयति। अन्यथा कथम एक शब्दः तु लिंगत्रये वर्तते। एकम् एका एकः इति एव रूपेण। तो यह अप्रधानवाची एक शब्दः है, प्रधानवाची एक शब्द क्षम्यतां, प्रधानवाची यह एक शब्दः सः तत्र सर्वेषु लिंगेषु वर्तते। संख्यावाची केवल एकवचनान्तः भवति इति बोध्यम्। अत्र अचाहि गृह्यमाणम् अत्र विशेष्यते, न पुनः अच गृह्यमाणेन। अत्र एक शब्दः यः वर्तते, अत्र लिंग विशिष्टस्य ग्रहणम् एक शब्द ह्रस्वत्वं प्रयोजति इति उक्तं वर्तते। तात्पर्यम् अस्ति अत्र उक्तं वर्तते अचश्च इति सूत्रे। यत्र ह्रस्वदीर्घ प्लुत शब्दैः ह्रस्वदीर्घ प्लुत विधीयते तत्र अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते इत्युक्तम् अस्ति। अत्र अचः इति षष्ठ्यन्तं षष्ठ्यन्तस्य पदस्य उपस्थितिः स्यात्। तद्विषये अत्र उच्यते अचाहि गृह्यमाणम् अत्र विशेष्यते। गृह्यमाणम् अत्र अचा विशेष्यते, न पुनः अच गृह्यमाणेन विशेष्यते। तो एवं एतस्य तात्पर्यं किं भवति एतस्य कथनस्य? अर्थात् अत्र अजन्तस्यैव अत्र ग्रहणं भवति। अजन्तस्य पूर्वपदस्य ग्रहणं भवति इति तात्पर्यम् अत्र जायते। एक शब्दस्य यः अच यत्र कुत्र स्थितः यत् तु उपस्थितत्वेन अचा गृह्यमाणे एक शब्दः विशेष्यते, एकस्य ह्रस्वः भवति। एवं किं विशिष्टस्य अचः अजन्तस्य, तो तत्र अलोन्त्यस्य इति नियमेन अत्र अन्त्यस्य ह्रस्वः भवति इति तावत् अर्थः भवति एतस्य। एवं तात्पर्यमत्र बोधितम्। पश्यामस्तावत् वयं भाष्यग्रन्थम् एतस्य सूत्रस्य। सूत्रकारः एतद्विषये किं कथयति? सूत्रकारः कथयति एक तद्धिते इति सूत्रस्य उदाहरणं किमस्ति? एक तद्धिते किम् उदाहरणं? तदा भाष्यकारः उदाहरणं प्रस्तौति एकत्वम् एकता इति। उच्यते एतत् प्रयोजनं न भवितुमर्हति।
कथमिति नहि तदस्ति प्रयोजनम् पुंवद्भावेनापि एतत् सिद्धम् अत्र पुंवद्भावोऽपि स्यात् तेन पुंवद्भावे सति एकत्वम् एकता इति भवितुमर्हेत् किमर्थम् अत्र ह्रस्वविधानेन अतएव उच्यते पुंवद्भावेनापि एतत् सिद्धम् उच्यते कथं पुंवद्भावः स्यात् तदा उच्यते तस्लादिष्वाकृत्वसूचः अनेन सूत्रेण अत्र पुंवद्भावः स्यात् इति सूत्रं पूर्वम् आगतमेव तदा उच्यते अस्तु तावत् इदं तर्हि प्रयोजनम् एतस्य भवितुमर्हति एकस्या आगतम् एकरूप्यम् एकमयम् अत्र तु नास्ति अत्र तस्लादिष्वाकृत्वसूचः इति सूत्रेण अत्र भवान् पुंवद्भावं नाम नैवं कर्तुमर्हति अतः अत्र तु भवितुमर्हति अस्तु तावत् भवितुमर्हति किन्तु विचारयतु तावत् यत्र भवान् दोषं दत्तवान् यत् एकता एकत्वम् इत्यत्र पुंवद्भावेनापि सिद्धं भवितुमर्हति अतः अत्र ह्रस्वस्य विधानं नैव भवितुमर्हति फलतः एतद् उदाहरणं न सम्भवम् तन्नोचितं कथमिति इदं चापि उदाहरणं भवितुमर्हति एकत्वम् एकता इति तर्हि पुनः दोषः स्मारितः अयि भो भवानेव उक्तं पूर्वं पुंवद्भावेनापि एतत् सिद्धम् इति पुनः कथं वदति एकत्वम् एकता इदं चाप्युदाहरणं भवितुमर्हति उच्यते न सिद्ध्यति कथम् उक्तम् एतत् पूर्वम् उक्तं त्वतलोर्गुणवचनस्य एक शब्दः यदा संख्यावाची भवति तदा गुणवचनः यदा च असहायवाची भवति तदा गुणवचनः न भवति यत्र त्वतल शब्दः गुणवचनात् त्वतल प्रत्ययो गुणवचनात् विधीयेते तत्र तु पुंवद्भावः भवितुमर्हति यत्र च एक शब्दः असहायवाची वर्तते यतोहि एक शब्दस्य अनेके अर्थाः वर्तन्ते प्रधानवाची अपि एक शब्दः वर्तते असहायवाची अपि एक शब्दः वर्तते संख्यावाची अपि एक शब्दः वर्तते तो यत्र असहायवाची वर्तते यत्र प्रधानवाची वर्तते तत्र एक शब्दः गुणीवाचकः भवति न तु गुणवाचकः यत्र गुणवाचकः वर्तते तत्रैव त्वतलोर्गुणवचनस्य इत्यस्य नियमसत्वात् पुंवद्भावः भवितुमर्हति यत्र संख्यावाची नास्ति पदार्थवाची वर्तते गुणीवाची वर्तते तत्र तु एतस्य प्रवृत्तिर्न भवति पुंवद्भावस्य तत्र ह्रस्वविधानार्थम् एतत् आवश्यकम् एतदुदाहरणम् तेन एकता एकत्वम् इत्यत्र यत्र एक शब्दः असहायवाची वर्तते तद् एकस्याः भावः एकत्वम् एकता इत्यत्र ह्रस्वत्वम् अनेन सूत्रेण विधीयते इति वक्तव्यम् अपि च एतत् उदाहरणं वर्तते एक तद्धिते इतर तद्धिते परे किन्तु एतस्मिन् सूत्रे तावत् अत्र उत्तरपदस्यापि अनुवृत्तिर्वर्तते तेन उत्तरपदस्य अनुवृत्तेः सत्वात् कथम् अनुवृत्तिर्वर्तते चकारेण एक तद्धिते च इति सूत्रे चकार शब्दः वर्तते तो अत्र चकार शब्देन उत्तरपदस्य अत्र अनुवृत्तिर्भवति तेन तद्धिते उत्तरपदे च परतः इति एतस्य सूत्रस्य अर्थः अत्र संभवति अत्र हि किं जायते अत्र एतस्मिन् सूत्रे उत्तरपदे इत्यस्य अनुवृत्तेः सत्वात् उत्तरपदे परेपि अत्र ह्रस्वविधानम् अनेन सूत्रेण क्रियते अतएव अत्र भाष्यकारः चिन्तयत्यपि किं चिन्तयति अथ उत्तरपदे किम् उदाहरणम् इति पृच्छति भाष्यकारः अत्र कथयति एकशाटी इत्युदाहरणं वर्तते एका चासौ साटी इति एकशाटी
उच्यते इदम उदाहरणं कथं भवितुमर्हति। इदम उदाहरणं तु नैव भवितुमर्हति। कथम् एका चासु साटी इति एकसाटी इत्यत्र पुंवद्भावेनापि ह्रस्वः स्यात्। पुंवद्भावे यदा स्यात् तर्हि एकशब्दः स्यात्। पुंवद्भावेनापि इति सिद्धम्। प्रश्नः भवति कथं पुंवद्भावः, अर्थात् केन सूत्रेण अत्र पुंवद्भावः स्यात्। तदा उच्यते समानाधिकरणलक्षणः पुंवद्भावः, अर्थात स्त्रियां पुंवद्भाषित पुंस्कादनु समानाधिकरणे स्त्रियां पूर्णी प्रियादिषु अनेन सूत्रेण अत्र पुंवद्भावः स्यात्। समानाधिकरणः पुंवद्भावः इत्यस्य तात्पर्यं वर्तते। तर्हि भवतु न नेदम् उदाहरणम् अस्माभिः अङ्गीक्रियते, अपरम् उदाहरणं दीयते। किञ्च तत् एकस्याः शाटी इति एक शाटी एतस्य भवतु न एकं शाटी इति उदाहरणं। किन्तु एकस्याः क्षीरम् एक क्षीरम्, एकस्याः गावः क्षीरम् इति एक क्षीरम् इति शब्दः भवति। अत्र एक शब्दस्य अत्र पुंवद्भावेन कार्यं न भवितुमर्हति इति कृत्वा अत्र अनेन सूत्रेण ह्रस्वविधानं भवति। तदर्थम् उत्तरपदे इति स्वीकरणीयं भवति। एकस्याः क्षीरम् एक क्षीरम्। अपि च यद् उदाहरणं भवता निराकृतं तदपि उदाहरणं भवितुमर्हति। कथम् अत्र एकस्याः स्त्रियः साटी इति तु यदा विग्रहः क्रियते तदा तु अत्र पुंवद्भावः स्त्रियां पूर्णी प्रियादिषु इति सूत्रेण न भवितुमर्हति। तत्र पुंवद्भावार्थ क्षमतां तत्र ह्रस्वार्थम् एतद् उदाहरणम् अत्र भवति सम्भवति। अतएव भाष्यकारे इदं चाप्युदाहरणम् एकषट् ननु चोक्तं पुंवद्भावेनापि एतत् सिद्धं। तदा उच्यते न सिद्धं। कथं न कोपधाया इति प्रतिषेधः प्राप्नोति। न कोपधाय इति सूत्रेण अत्र प्रतिषेधः स्यात्। यतोहि न कोपधायाः इति सूत्रं यद् वर्तते तत् अत्र किं प्रतिपादयति। तत् सूत्रं कथयति यत् अत्र पुंवद्भावः न भवितुमर्हति। यतोहि अत्र उपधायां ककारः वर्तते, अतः अत्र पुंवद्भावः न भवितुमर्हति। एतस्य सूत्रस्य तावत् कः अर्थः न कोपधायाः तद्विषये चिन्त्यते। यतोहि अत्र न कोपधायाः इति सूत्र विषये अत्र एवमेव मुख्यतया अत्र उक्तम् अस्ति यत् कोपधा ककारोपधायाः अत्र ककारोपधा यत्र वर्तते तत्र पुंवद्भावः न भवति इति अनेन रूपेण अत्र प्रतिपादितम्। अतएव अत्र भाष्यकारः कथयति न कोपधा इति प्रतिषेधः प्राप्नोति। तदा उच्यते नैषः अस्ति प्रतिषेधः। अत्र उच्यते नैषोऽस्ति प्रतिषेधः। अयं प्रतिषेधः अत्र न भवितुमर्हति न कोपधा इति। अतः अत्र पुंवद्भावः भवितुमर्हति। उक्तमेतत् कोपध प्रतिषेधे तद्धित वुग्रहणम्, अर्थात् यत्र तद्धितस्य प्रतिषेधः भवति तत्र वुग्रहणं। वुग्रहणम् अर्थात् यत्र वूञ प्रत्ययः वुन प्रत्ययः भवति तस्य स्थाने यः अकादेशः तथा भूतः यः ककारोपधकः तस्यैव अत्र ग्रहणं भवति, अन्यस्य ग्रहणम् अत्र न भवति इत्यर्थः। एवं रूपेण अत्र प्रतिपादितमस्ति। तेन तत्र पुंवद्भावः भवति यत्र तथा उच्यते, अन्यत्र सर्वत्र पुंवद्भावः न भवितुमर्हति इत्येवं रूपेण अत्र विचारः सञ्जातः। यतोहि अत्र न कोपधाया इति सूत्रस्य तावत् अर्थः अपि तथैव वर्तते। तत् सूत्रं कथयति तावत् यत्
कोपधायाः स्त्रियः पुंवद्भावः न भवति। पाचिका भार्या, कारिका भार्या, मद्रिका भार्या, भद्रिका भार्या इत्येवम् उक्तमस्ति। एतानि उदाहरणानि अपि दत्तानि सन्ति। परन्तु कोपद प्रत्यये तद्धित भूग्रहणं कर्तव्यं, तेन पाकभार्या भेकभार्या इत्यत्र न भवति। यत्र अक इति स्वरूपम् आयात् तत्र भवति अर्थः। एवम् अत्र तथा चिन्तनं वर्तते। तात्पर्यं वर्तते तद्धितस्य यः ककारः, बोश्च यः ककारः, तद्धितस्य यः ककारः अथवा बोश्च अर्थात् बु इत्यस्थाने यः ककारः वर्तते तस्यैव भवति, अन्यस्य न भवति इति तस्य कोपद प्रत्यये तद्धितो ग्रहणं कर्तव्यम् इत्यस्य तात्पर्यम् आयाति। तेन अत्र न भवति इति कृत्वा अत्र एतत् उदाहरणम्, अत्र एकसाटि इत्युदाहरणम् अत्र न भवति। न उक्तमेतत् कोपद प्रत्यये तद्धितो ग्रहणं करणीयम्। इत्थम् एतस्य सूत्रस्यापि विषये विचारः सञ्जातः भाष्यदृष्ट्या। अधुना वयं खित्यनव्ययस्य इति सूत्रविषये चिन्तयामः। खित्यनव्ययस्य इति सूत्रस्य तावत् व्याख्यानं कुर्वन् काशिकाकारः कथयति, खिदन्ते उत्तरपदे अनव्ययस्य ह्रस्वः भवति। यः अनव्ययः अच वर्तते तस्य ह्रस्वः भवति। कस्मिन् परे? खिदन्ते परे। यथा कालीं मन्य, आत्मानं कालीं मन्यते इति विग्रहे अत्र खच् प्रत्ययः भवति, खश् प्रत्ययः भवति। खश् प्रत्यये कृते अत्र कालीं मन्यः इति भवति, अत्र ह्रस्वः भवति खित्यनव्ययस्य इति सूत्रेण। एवं हरिणीं मन्य, आत्मानं हरिणीं मन्यते या काचन स्त्री, आत्मानं कालीं मन्यते या काचन स्त्री, तत्र काली पूर्वक मन धातोः हरिणी पूर्वक मन धातोः अत्र खश् प्रत्ययः भवति। अत्र षित्वात् अत्र दिवादिभ्यः शन् इति शन् प्रत्यये कृते सति अत्र कालीं तत्र मुमादेशे मुमागमे च कृते सति कालीं मन्या हरिणीं मन्ये इति रूपं भवति। मुमः ह्रस्वः न बाध्यते, मुमा ह्रस्वो न बाध्यते। कश्चन एवं भूतं कथयेत् यत् अत्र मुमागमस्यापि प्राप्तिः वर्तते, ह्रस्वस्यापि प्राप्तिः वर्तते। यदा मुमागमः भवति तर्हि अत्र किं स्यात्? यतोहि मुम् यत् वर्तते तत् मित् अस्ति, अन्त्याचः परः तस्य अवयवः स्यात्, समुदायस्य अवयवः स्यात्। तर्हि अत्र ह्रस्वः न भवितुम् अर्हेत्। अत्र मकारान्तत्वं स्यात्, न तु ईकारान्तत्वम्, अर्थात् इक्त्वं न भवेत् स्यात्। ततो उच्यते पूर्वं ह्रस्वः भवति अनन्तरं मुम् भवति, अतः मुमः ह्रस्वो न बाध्यते। अन्यथा हि ह्रस्वानुशासनम् अनर्थकं स्यात्, अर्थात् ह्रस्वः कुत्रापि स्यादेव न भवेत्, खित्यनव्ययस्य इति सूत्रमेव व्यर्थं स्यात्। अतः मुमागमेन अतः ह्रस्वः न बाध्यते इत्युक्तं वर्तते। अनव्यस्येति किम्? अनव्ययस्य ह्रस्वः भवति, अव्ययस्य न भवति। दोषामन्यमहः, दोषामन्यम् अह, तो अह दोषां मन्यते कश्चन, अत्र दोषामन्यः भवति, अत्र ह्रस्वः न भवति। दिवामन्यः, रात्रिं दिवां मन्यते कश्चन, अत्रापि यद्यपि खश् प्रत्ययः भवति किन्तु अत्र ह्रस्वः न भवति। अनव्यस्य सत्वात् अनव्यस्य इत्यदेव ज्ञापकात् इह खिदन्त ग्रहणं, खिदन्तस्य ग्रहणं भवति, अन्यस्य ग्रहणं भवति। तो एवं एतस्य सूत्रस्य विषये अत्र विचारः समागतः। भाष्यग्रन्थं पश्यामस्तावत् वयं भाष्ये अत्र भूयान् विचारः वर्तते। एवं भूताः विचाराः यथा भाष्ये सन्ति अन्यत्र न वर्तन्ते। अतः भाष्यग्रन्थं विना तस्य सूत्रस्य सम्यक् विचारः अन्यत्र नोपलभ्यते। अतः भाष्यविचारः सर्वेषां कृते आवश्यकः वर्तते।
खित्यनभ्यास इति सूत्र विषये भाष्यकारः कथयति खिति ह्रस्वा प्रसिद्धिरनजन्तत्वात्, अर्थात खित प्रत्यय परे अजन्तत्वम् अस्त्येव नहि। कथमिति मुमा व्यवधानस्य सत्वात्, अतः ह्रस्वस्य अप्रसिद्धि अर्थात खित्यनभ्यस्य इति सूत्रं व्यर्थम् अजन्तस्य तस्य अभावात्। कथमिति यतो हि ह्रस्वस्य विधानं तेन अचः इति षष्ठ्यन्तं पदम् उपतिष्ठते, तेन अजन्तस्य पूर्वपदस्य ह्रस्वः भवति इत्यर्थः जायते। अत्र मुमागमे सति तस्य अजन्तत्वं नश्यति, तर्हि ह्रस्वः कथं स्यात्? अतः ह्रस्वस्य अप्रसिद्धि अनजन्तत्वात् इत्युक्तं वर्तते। खिति ह्रस्वस्य अप्रसिद्धि कालीं मन्यः हरिणीं मन्यः किं कारणम्? अनजन्तत्वात् नुं कृते अनजन्तत्वात् ह्रस्वत्वं न प्राप्नोति इति। अत्र विषये कैयटस्य चिन्तनम् अस्माभिः अवश्यमेव द्रष्टव्यम्। खिति ह्रस्वा प्रसिद्धिः इति प्रतीकमादाय अत्र कैयटः चिन्तयति इहे ह्रस्वश्रुत्या अचि उपस्थिते अचा पूर्वपदस्य विशेषणात् अजन्तस्य पूर्वपदस्य ह्रस्वः भवति एवं रूपेण तस्य अर्थः करणीयः स्यात्। पूर्वपदेन तु अचि विशेष्यमाणे वाङ् मन्यादिष्वपि ह्रस्वत्व प्रसंगः स्यात्, तत्र मुमि कृते अनजन्तत्वात् ह्रस्वस्य अप्रसंगः अथ स्तनन्धयादिषु सावकाशः मुमागमः, अतः कालिं मन्यादिषु ह्रस्वत्वेन बाध्यते। यद्यपि इत्थं वक्तुं शक्यते, तथापि मुम न प्राप्नोति इति मुमर्थः यत्नः कर्तव्यः। अतः अत्र किं करणीयं, कथं भूतः यत्नः करणीयः इति विषये भाष्यकारः अत्र किं कुर्यात् इति विषये वयम् अग्रे पश्यामः। अग्रे भाष्यकारः कथम् एतद्विषये स्वीयं व्याख्यानं प्रस्तौति। अग्रे तावत् वार्तिकं वर्तते सिद्धं तु ह्रस्वान्तस्य मुं वचनात्, अर्थात एतत् सिद्धं। कथं सिद्धं? यतो हि ह्रस्वान्तस्य मुं कथनं वर्तते, तो यावत् ह्रस्वः न भवति तावत् मुमागमः एव न स्यात्। यतो हि खित्यनव्ययस्य इति सूत्रस्य तावत् यः अर्थः कृतः वर्तते, न क्षमता अरुर्दिशन्तस्य मुम् इति सूत्रेण मुमागम विधायकं सूत्रं यद् वर्तते तत्र अरुर्दिशन्तस्य मुम् इत्येव सूत्रं वर्तते। तत्सूत्रं किं कथयति? यत् अरुष द्विषत् इत्यतयो अजन्तानां च खिदन्ते उत्तरपदे मुमागमः भवति अनव्ययस्य, अत्र ह्रस्वः इत्यस्यापि सम्बन्धः भवति। ह्रस्वान्तस्य मुमागमः भवति इति वक्तव्यम्। अतएव अत्र भाष्यकारः कथयति सिद्धं तु ह्रस्वान्तस्य मुं वचनात्। वयम् इत्थं स्वीकुर्मः यत् ह्रस्वान्तस्य मुमागमः भवति, अर्थात ह्रस्व विधान मुमागमस्य अत्र तत्र उपकारकं वर्तते। यत् सिद्धमेतत् कथं ह्रस्वान्तस्य मुं भवति इति वक्तव्यम्। उच्यते एवं न वक्तुं शक्यते भो। कथमिति? संनियोगात् वा अथवा संनियोगः करिष्यते। संनियोगः नाम कः एषः यत्नश्च चोद्यते संनियोगो नाम कथं भूतः अयं यत्नः यः अत्र संनियोगे असंनियोगः नाम कथ्यते। उच्यते चकारः कर्तव्यः खित्यनव्ययस्य च एवं रूपेण अत्र चकारः करणीयः स्यात्। चकारः अत्र कर्तव्यः, चकारः कर्तव्यः मुम च एवं रूपेण। किंच यच्च अन्यत् प्राप्नोति, किंच अन्यत् प्राप्नोति ह्रस्वत्वं, तदा उच्यते एवं तु भवितुमर्हति। चकारेण अत्र पूर्वं ह्रस्वत्वम् अनन्तरं तत्र मुं भवति, एवं भवितुमर्हति। किन्तु एकः दोषः। कः दोषः?
सूत्रम तर्हि भिद्यते सूत्र भेद स्यात् तदा उच्यते भवानेव पूर्वम् उक्तम् अस्ति भवता एव पूर्वं कथितम् अस्ति यत् खीति ह्रस्वा प्रसिद्धि अनजन्तत्वात् इति तर्हि कथम् एतस्य परिहारः स्यात् उच्यते परिहृतम् एतत् सिद्धं तु ह्रस्वान्तस्य मुं वचनात् इति तर्हि यदा एवम् उच्यते ह्रस्वान्तस्य मुं वचनात् सिद्धं तु इति भवान् कथयति तर्हि खित्यनव्ययस्य अत्र किं करणीयं स्यात् अत्र ह्रस्वग्रहणं करणीयं स्यात् तत्तर्हि ह्रस्वग्रहणं कर्तव्यम् उच्यते न कर्तव्यम् अत्र प्रकृतम् अनुवर्तते अर्थात् पूर्वसूत्रात् ह्रस्वस्य अनुवृत्तिः भवति किं च पूर्वसूत्रं यस्मात् ह्रस्वः इत्यस्य अनुवृत्तिः क्रियते क्व प्रकृतम् इकोस् ह्रस्वो ङो गालवस्य तो इको ह्रस्वो ङो गालवस्य इत्यत्र ह्रस्वः इत्यस्य अनुवृत्तिर्भवति ह्रस्व इति प्रथमा निर्दिष्टं वर्तते तद्वै प्रथमा निर्दिष्टं षष्ठी निर्दिष्टेन चेह अर्थः यतो हि ह्रस्वस्य मुं भवति एवं रूपेण अत्र ह्रस्वः करणीयः स्यात् अत्र तु इको ह्रस्वो ङो गालवस्य इति सूत्रे यः ह्रस्वशब्दः पठितः सः प्रथमान्तः वर्तते तर्हि प्रथमान्तम् उद्दिश्य विधानं कथं भवति षष्ठ्यन्तं निर्दिश्य तत्र विधानं क्रियते अयं नियमः भवति तर्हि कथमत्र षष्ठी स्यात् उच्यते खीति अनव्ययस्य इति खित्यनव्ययस्य इति सूत्रे खीति इति सप्तम्यन्तं पदम् तो खीति इति एषा या सप्तमी सा ह्रस्व इति प्रथमायाः षष्ठीं प्रकल्पयिष्यति कथं तस्मिन् दृष्टे पूर्वस्य इति सूत्रात् सप्तमी निर्देशः यः वर्तते सोऽपि षष्ठ्यन्तं पदं प्रकल्पयति यद्यपि एवं तत्र परिभाषा वर्तते उभय निर्देशे पंचमी निर्देशो बलीयान् यत्र पंचमी निर्देशः सप्तमी निर्देशद्वयं वर्तते तत्र पंचमी निर्देशेन सप्तमी निर्देशः बाध्यते अर्थात् षष्ठ्यत्वेन प्रकल्पते क्वचित् एवं भवति यत् सप्तमी निर्देशः पंचमी निर्देशं षष्ठीं प्रकल्पयति इत्थमपि दृश्यते किन्तु सप्तमी निर्देशः अत्र वर्तते अथ च ह्रस्वः इत्यत्र प्रथमा निर्देशः वर्तते फलतः अत्र सप्तमी निर्देशः प्रथमान्तं निर्दिष्टं षष्ठीं प्रकल्पयिष्यति तेन अत्र ह्रस्वस्य मुं भवति एवं रूपेण वक्तुं शक्यते खित्येषा सप्तमी ह्रस्वः इति प्रथमायाः षष्ठीं प्रकल्पयिष्यति तस्मिन् दृष्टे पूर्वस्य इति नियमात् एवं रूपेण भाष्यकारः प्रतिपादयति अत्र कैयटस्य कथनं वर्तते यत् तद्विषये वयं विचारयामः यतो हि अत्र खीति इत्येषा सप्तमी ह्रस्वः प्रथमायाः षष्ठीं प्रकल्पयिष्यति इति भाष्यग्रन्थः इमं भाष्यग्रन्थम् आदाय प्रतीकत्वेन अत्र कैयटः कथयति इह सूत्रे ह्रस्वस्य विधीयमानत्वात् खीतीति सप्तम्याः षष्ठी प्रकल्पनं नास्ति उत्तरसूत्रे तु खीत्यनुवृत्तता सप्तमी ह्रस्वः इति प्रथमायाः षष्ठीं प्रकल्पयिष्यति उत्तरसूत्रे तु खीति इत्यस्य अनुवृत्ता सप्तमी अर्थात् एतस्मिन् खित्यनव्यति सूत्रे षष्ठीं न प्रकल्पयिष्यति किन्तु खित्यनव्यस्य इत्यस्मात् खीति इति पदस्य या अनुवृत्तिः भवति एतस्मात् पश्चात् वर्तमानं यत् अरुर्द्विषन्तस्य मुम् इति सूत्रे सा या सप्तमी खीति इति अनुवृत्तस्य खीति इति पदस्य या सप्तमी सा अत्र षष्ठीं प्रकल्पयिष्यति ह्रस्व इति पदम् अतएव अत्र कथयति उत्तरसूत्रे तु खीति इति अनुवृत्ता या सप्तमी ह्रस्वः इति प्रथमायाः षष्ठीं प्रकल्पयति तत्र खालिं मन्यादिषु स्तनन्धयादिषु च पर्जन्यबल लक्षण प्रवृत्त्या कृते ह्रस्वत्वे ह्रस्वान्तस्य मुआग यत्र ह्रस्वः भवति तत्रापि ह्रस्वः भवति एवं कथं पर्जन्यबल लक्षणं रजबल लक्षणानि प्रवर्तन्ते इति नियमात् यथा पर्जन्यः
जलेपि वर्षति स्थले वर्षति एवं शास्त्र एवमेव दीर्घेपि दीर्घकार्यं भवति ह्रस्वेपि ह्रस्वकार्यं भवति प्लुते प्लुतकार्यं भवति तस्य सूत्रस्य तत्र प्रवृत्तस्य प्रवृत्तेः सत्त्वात् इति अयं नियमः। तेन अत्र काशिका क्षम्यताम् अत्र कैयटः कथयति पर्जन्यलक्षणप्रवृत्ता कृते ह्रस्वत्वे ह्रस्वान्तस्य मुमागमः इति ह्रस्वमुमागमयोः निमित्तिभावात् उत्सर्गापवादभावः अर्थात् उत्सर्गापवादभावः नास्ति तत् इति बोध्यम् इति एकं समाधानं। कश्चन अपरोपि यात्मानम् अधिकं बुद्धिमन्तं मन्यते तथा भूतः कश्चन एकदेशी स च अपरं समाधानं प्रस्तौति अथवा खिति ह्रस्वो भवति इत्युच्यते खित्यनन्तरः ह्रस्वभावी नास्ति इति कृत्वा भूतपूर्वगतिर्विज्ञास्यते अजन्तं यद्भूतपूर्वम् अर्थात् मुमागमेपि यद्भूतपूर्वम् अजन्तं तमादाय अत्र ह्रस्वविधानं भवितुमर्हति इति कश्चन एकदेशी एतस्य समाधानमाह। अपरः कश्चन एकदेशी भिन्नं स्वरूपम् अत्र प्रस्तौति अथवा कार्यकालं संज्ञा परिभाषां यत्र कार्यं तत्र द्रष्टव्यं खिति ह्रस्वो भवति इति उपस्थितम् इदं भवति अचा इति तत्र वचनात् अनजन्तस्या भविष्यति वचन सामर्थ्यात्यर्थः। यत्र तत्र प्रश्नः भवति चेत् तत्र भवति तर्हि वाक्मन्यः इत्यत्र वाक्घटकस्य आकारस्य अत्र ह्रस्वः स्यात् तेन वग्मन्यः इति स्यात् तर्हि इहापि तर्हि वचनात् प्राप्नोति वाक्मन्यः उच्यते नैतदस्ति इक इति वर्तते अतः इकः एव ह्रस्वः भवति वाक् इत्यत्र आकारः वर्तते इक नास्ति अतः न भवितुमर्हति। एवमपि खट्वं मन्यः अत्रापि न प्राप्नोति उच्यते नैष दोषः आप ग्रहणव प्रकृतम् अनुवर्तते आप इत्यस्यापि यतोहि यदा इकः इत्यस्य अनुवृत्तिर्मन्यते तत् खट्वं मन्यः इत्यत्र न स्यात् यद्यपि तत्रापि ह्रस्वः भवति तदा उच्यते एवम् अस्ति तत्र न प्राप्नोति किन्तु अत्र दोषः नास्ति कथम् अत्र आप ग्रहणं प्रकृतम् अनुवर्तते आप ग्रहणं प्रकृतम् अनुवर्तते प्रकृतम् अर्थात् प्रकरण प्राप्तात् सूत्रात् आप ग्रहणम् अनुवर्तते क्व प्रकृतम् अर्थात् प्रकरणं किमस्ति तदा उच्यते ज्ञापो संज्ञा छन्दसोर्बहुलम् इति सूत्रे ज्ञापो इति पदं वर्तते तस्मात् आपः इत्यस्य अनुवृत्तिर्भवति तेन ज्ञान्तस्यापि ह्रस्वः भवति आपः अपि ह्रस्वः भवति तो ज्ञापो संज्ञा छन्दसोर्बहुलम् इति सूत्रात् अत्र आपः इति अनुवर्तते। एवं सर्वं तावत् एकदेशी समाधानम् आदाय अत्र सिद्धान्तरूपेण भाष्यकारः वक्ति एवमपि कीलालपं मन्यः शुभं यं मन्यः अत्रापि न प्राप्नोति अत्रापि तथैव स्यात् यतोहि अत्र किलालपा शुभं या अत्र आवन्तत्वं नास्ति तर्हि अत्र ह्रस्वः कथं स्यात् तेन किं भवति यत् समाधानं पूर्वं कृतम् आसीत् यत् ह्रस्वः भवति अनन्तरं मुमागमः भवति तो मुमागम ह्रस्वयोः निमित्तनैमित्तिभावः तर्हि अत्र नैमित्ततः पूर्वं निमित्तस्य सत्ता अपेक्षिता भवति इति कृत्वा पूर्वं ह्रस्वः अनन्तरं मुमागमः इति वक्तुं शक्यते। तस्मात् पूर्वोक्तौ एव परिहारौ अनेन भाष्यकारः सूचयति। अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।